नेताभिः सह सम्मेलनं समाचरितम्। उक्तं यत् द्रुतगत्या परिवर्तमाने वैश्विक परिदृश्ये ऊर्जा स्वास्थ्य कृषि समानेषु क्षेत्रेषु विविधाः नूतनावसराः समुत्पद्यन्ते। संसदः अर्थसंकल्पनासत्रं जनवरी 31 दिनाङ्कतः समारभते। रक्षामंत्री राजनाथ सिंह अद्य देहरादूने 7मे सशस्त्र सेना पूर्व सैनिक दिवस समारोहे अध्यक्षतां करिष्यति। सकल सेना प्रमुखः अथ सेनात्रयस्य प्रमुखाः राष्ट्रिय समर स्मारके श्रद्धांजलिं समर्पयिष्यन्ति। गृहमंत्री अमित शाह अद्य गुजरातं गमिष्यति। श्री जगन्नाथ मन्दिरे दर्शनं पूजार्चनं च अनुष्ठास्यति। अमित शाह उत्तरायण पतंग महोत्सवे चापि सहभागितां करिष्यति। जापानस्य प्रधानमंत्री किशिदा अमेरिकीयं राष्ट्रपतिं जो बाइडन इत्यमुं मेलितवान्। कथितं यत् अस्माभिः चीनस्य संभावनानि सम्मिल्य सम्मुखीकरणीयानि भविष्यन्ति। तत्रैव बाइडन इत्यनेन जापानस्य सुरक्षा सबलं समर्थिता। राउरकेलायां FIH हॉकी विश्वचषके भारतेन स्पर्धायाः समारम्भः विजयेन सह कृतः। अथ प्रथमे द्वन्द्वे स्पेन् दलं पराभूतम्। प्रतियोगितायाम् अद्य 14 स्पर्धाः खेलिष्यन्ते। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी नवदिल्ल्यां स्थिते नीति आयोगे अर्थशास्त्रिभिः समं सम्मेलनं समाचरितवान्। सम्मेलने वित्तमन्त्री पदासीना निर्मला सीतारमणः, नीत्यायोगस्य उपाध्यक्षः सुमन बेरी अथ अन्ये विशेषज्ञाः अपि उपस्थिताः आसन्। अत्रान्तरे वैश्विक अर्थव्यवस्थायाः प्रतिकूलस्थितिमध्ये भारतस्य विकासार्थिक सामर्थ्यविषये चर्चा विहिता। प्रधानमन्त्रिणा अत्र वैश्विकार्थिक परिदृश्यद्वारा समुत्पन्नेभ्यः अवसरेभ्यः लाभे बलं प्रदत्तम्। प्रधानमंत्री मोदी डिजिटल क्षेत्रे समाचर्यमाणां देशस्य सफलतां प्रशंसितवान्। सम्पूर्णे देशे वित्तप्रविधेः सजवम् उपयोगमधिकृत्य चापि सः अनुशंसां कृतवान्। प्रधानमन्त्रिणा भारतस्य विकासयात्रायां नारीशक्तिः महत्त्वपूर्णकारकत्वेन प्रतिपादिता। संसदः आयव्ययपत्रकसत्रम् ऐषमः अन्तिमदिनाङ्कतः आरप्स्यते। केन्द्रीयं वित्तसंकल्पनासत्रं फरवरी मासे प्रस्तोष्यते। लोकसभा राज्यसभयोः समन्विते समुपवेशने सत्रस्य समारम्भे राष्ट्रपति पदासीना द्रौपदी मुर्मुः सम्बोधयिष्यति। अथ सत्रस्य प्रथमे दिने द्वयोः सदनयोः आर्थिकसर्वेक्षणमपि प्रस्तोष्यते। आयव्यय संकल्पना सत्रम् अप्रैल मासस्य 6 दिनाङ्कं यावत् प्रचलिष्यति। अत्रान्तरे 66 दिनाङ्केषु 27 उपवेशनानि विधास्यन्ते। संसदीय कार्यमन्त्री प्रह्लाद जोशी उक्तवान् यत् फरवरी मासस्य 14 दिनाङ्कतः आरभ्य मार्च मासस्य 12 दिनाङ्कं यावत् सामान्यः अवकाशः स्थापयिष्यते। अत्रान्तरे विभागे सम्बद्धाः संसदीय स्थायी समितयः अनुदान अध्यर्थनायाः अन्वीक्षणं करिष्यन्ति। सममेव निजमन्त्रालयैः समं विभागसम्बद्धानि प्रवेदनानि अपि सज्जितानि करिष्यन्ति। विकासशील देशेभ्यः स्वीय प्रतिबद्धताम् अग्रे वर्धयन् प्रधानमन्त्री मोदी शुक्रवासरे महत्त्वपूर्णनिर्णयान् घोषितवान्। भारतस्य अध्यक्षतायाम् आयोजितस्य द्विदिवसीय वॉइस ऑफ ग्लोबल साउथ समिट इति सम्मेलनस्य द्वितीये दिवसे एताः घोषणाः प्रधानमन्त्रिणा विहिताः। आभासीय माध्यमेन स्वीये वक्तव्ये प्रधानमन्त्री प्रोक्तवान् यत् वयं सम्पूर्ण मानवतायै समृद्धि कल्याणाय वृद्धिकारकं तथाविधं वैश्विककरणम् इच्छामः यत् हि मानवकेन्द्रितं भवेत्। प्रधानमन्त्री मोदी घोषितवान् यत् भारतम् एकं ग्लोबल साउथ सेंटर ऑफ एक्सीलेंस अर्थात् वैश्विक दक्षिण विशिष्ट केन्द्रं स्थापयिष्यति। इंडिया विल एस्टैब्लिश अ ग्लोबल साउथ Center of Excellence. This institution will undertake research on development solutions or best practices of any of our countries, which can be scaled and implemented in other members of the Global South.
As an example, the digital public goods developed by India in fields like electronic payments, health, education, or e-governance can be useful for many other developing countries. प्रधानमंत्री मोदी विकासशील देशेभ्यः प्राकृतिक आपदः मानवीय संकटस्थितौ आवश्यक चिकित्सा साहाय्योपलब्धये एकस्य अभियानस्य घोषणां कृतवान्। अस्य आरोग्य मैत्री इति नाम अस्ति। We will launch a Global South Science and Technology Initiative to share our experience, to share our expertise with other developing nations. During the COVID pandemic, India's Vaccine Maitri initiative supplied made in India vaccines to over 100 nations. I would now like to announce a new Arogya Maitri project. Under this project, India will provide essential medical supplies to any developing country affected by natural disasters or humanitarian crises. रक्षामंत्री राजनाथ सिंह अद्य देहरादून नगरे सप्तमे सशस्त्र सेना भूतपूर्व सैनिक दिवस समारोहे अध्यक्षतां करिष्यति। सममेव रक्षामंत्री सशस्त्र सेना भूतपूर्व सैनिक मार्गयात्रां चापि संबोधयिष्यति। तत्र रक्षामंत्री भारतीय सेनायाः अथ CLW ग्लोबल संयुक्त साहसिक खेलोपक्रमस्य सोल ऑफ स्टील अल्पाइन चैलेंज इत्यस्याः अपि शुभारम्भं करिष्यति। नीतिघाट्यां स्थितां गमशालीं यावत् चतुश्चक्रिकाभियानं हरितध्वजप्रदर्शनपुरस्सरम् एषः खेलोपक्रमः तेन समारब्धः। तत्रैव रक्षामंत्री सशस्त्रबलानां सर्वोच्चबलिदानाय अथ तेषां समर्पितसेवायै श्रद्धाञ्जलिमुद्दिश्य उत्तराखण्ड युद्धस्मारक ट्रस्ट द्वारा विकसितं शौर्यस्थलमपि समर्पयिष्यति। अत्र कार्यक्रमे पूर्वसैनिकेभ्यः पदकस्मारिका मान्यता प्रमाणपत्रादिद्वारा सम्मानमपि प्रदास्यते। प्रवर्तमानवर्षे अयं कार्यक्रमः त्रिभिः सेवामुख्यालयैः अधिदेशं नवस्थलेषु आयोज्यमानः अस्ति। अवधेयं यत् सशस्त्रबलपूर्वसैनिकदिवसः प्रतिवर्षं जनवरी 14 तिथौ आमान्यते। यतोहि गतशताब्द्याः 53तमे वर्षे अस्मिन् एव दिनाङ्के भारतीयसेनायाः प्रथमः भारतीय कमाण्डर इन चीफ फील्ड मार्शल KM करियप्पा औपचारिकरूपेण सेवानिवृत्तः अभवत्। KM करियप्पा वर्येण गतशताब्द्याः 47तमे वर्षीये युद्धे भारतीयसेनायाः नेतृत्वं विहितवान् आसीत्। अतः अयं दिवसः अस्माकं सम्मानितेभ्यः भूतपूर्वसैनिकेभ्यः समर्पितः अस्ति। केन्द्रीय गृह सहकारिता मन्त्री अमित शाह अद्य गुजरात यात्रायां भविष्यति। अमित शाह जगन्नाथ मन्दिरे दर्शनं पूजार्चनं च करिष्यति। तत्रैव उत्तरायण वाताट महोत्सव कार्यक्रमे अपि भागग्रहणं करिष्यति। अमित शाह गान्धीनगरे पौराणिक कपिलेश्वर महादेव मन्दिरस्य अपि दर्शनं करिष्यति। जापानस्य प्रधानमन्त्री फुमियो किशिदा अमेरिका यात्रायै गतः अस्ति। अत्रान्तरे सः स्वीये एकस्मिन् भाषणे उक्तवान् यत् जापान अमेरिका यूरोपेति त्रिभिः देशैः सम्मिल्य चीनदेशः सम्मुखीकरणीयः। प्रधानमन्त्री किशिदा कथितवान् यत् अन्ताराष्ट्रियसमुदायः ऐतिहासिकीं स्थितिं सम्मुखीकरोति यत्र मुक्तस्थिरा अन्ताराष्ट्रियव्यवस्थायां चिन्ताकुलां स्थितिः समुत्पन्ना सञ्जाता। इतः पूर्वं फुमियो किशिदा इत्यनेन समं सम्मेलनावधौ अमेरिकीयः राष्ट्रपतिः जो बाइडन जापानस्य सुरक्षायाः सबलं समर्थनं कृतवान् आसीत्। राष्ट्रपतिना बाइडन इत्यनेन जापानस्य रक्षापरिष्काराणामपि प्रशंसां विहितवान्। प्रधानमन्त्रिणः फुमियो किशिदा इत्येतस्य उपस्थितौ नासा मुख्यालये जापानस्य विदेशमन्त्री योशिमासा हयाशी अथ अमेरिकीयः तत्समक्षः एंटनी ब्लिंकन अन्तरिक्षसहयोगमालक्ष्य एकं प्रमुखं सन्धिपत्रम् अपि हस्ताक्षरितवन्तौ।
जनवरी मासस्य 13 दिनाङ्के शुक्रवासरे मेरठस्थितस्य गुरुकुलप्रभाताश्रमस्य स्वामी समर्पणानन्द वैदिक शोध संस्थानद्वारा अखिल भारतीय वैदिक शोध संगोष्ठी सम्पन्ना। एतस्याः विषयः आसीत् वैदिक यागः मीमांसा दर्शनं च। ध्यातव्यमस्ति यत् शोधसंगोष्ठ्याः समायोजनं वैदिकवाङ्मयस्य मूर्धन्य विद्वत्तल्लजानां शास्त्रार्थ समरकेसरीणां पूज्यानां स्वामी समर्पणानन्द सरस्वतीनां स्वनामधन्यानां सन्न्यासात् प्राक् पंडित बुद्धदेव विद्यालंकार नाम्नां प्रथितानां निर्वाणदिवसावसरे प्रतिवर्षं सम्पद्यते। शोधसंगोष्ठ्याः उद्घाटनसत्रसमारोहस्य विषयप्रवर्तकः दिल्ली विश्वविद्यालयस्य संस्कृतविभागाध्यक्षः प्रोफेसर ओमनाथ बिमली विषय प्रतिपादने यज्ञीय विविध स्वरूप बोधनं विना भारतीय संस्कृतिः उत यज्ञीय संस्कृतिः न सम्यक् ज्ञातुं शक्यते। पूर्व मीमांसकों का प्रथम वर्ग का मानता है। पूर्व मीमांसकों के द्वितीय वर्ग का मानना है कि वेदस्य मुख्य भागः आरण्यकः भागः आरण्यक ग्रंथ प्रतिपाद्यः शारीरिक क्रिया एवं वेदार्थः। जबकि उपनिषदवादियों का मानना है कि उपनिषद ही वेद का मुख्य भाग है और उपनिषद प्रतिपाद्य जो आत्मज्ञान है वह ही वेदांत है। इस तरह से वेद क्या है और वेदांत क्या है इसको लेकर के मतभेद है मीमांसकों के बीच में। अब भट्ट मीमांसक लोग मानते हैं कि शारीरिक क्रिया ही यज्ञ दान आदि शारीरिक क्रिया ही वेद का अर्थ है। अब यहाँ देखिए आइडिया ये था कि आम्नायस्य क्रियार्थत्वात् अनर्थक्यम तदर्थानाम्। मुख्यातिथि पदभूषितः नवदिल्लीस्थस्य श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपति पदालंकृतः प्रोफेसर मुरली मनोहर पाठकः ऋग्वेद संहितायां यज्ञस्य त्रिविध रूप विवरणं कथयन् वैदिक यागान् विशदय्य स्पष्टीकृतवान्। नवदिल्लीस्थस्य जवाहरलाल नेहरू विश्वविद्यालयस्य सारस्वतातिथिः प्रोफेसर संतोष कुमार शुक्लः मीमांसा दर्शन स्वरूपाना अनावरणम् अथापि दिल्ली विश्वविद्यालयस्य प्रोफेसर पंकज मिश्रः वैदिक याग विवरणम् अदात्। वैदिक शोध संगोष्ठ्या अध्यक्षः हरियाणा वास्तव्यः वैदिक विद्वान् डॉक्टर निरंजन लाल मंगलः ज्ञानयज्ञ कार्यक्रमस्य संवर्धनम् अकरोत्। अनेन सहैव देशस्य विभिन्न संस्थानेभ्यः वेदविद्वांसः शोधछात्राश्च उपस्थिताः वैदिक याग मीमांसा दर्शनम् आमार्तण्डस्वरूपं प्रतिपादितवन्तः। गुरुकुल प्रभाताश्रमस्य कुलाधिपतयः पूज्य श्री स्वामी विवेकानंद सरस्वती वर्याः आशीर्वचन स्वरूपाथेयेन सह वेदयाग मीमांसा दर्शन संदर्भे भारतीय संस्कृति संरक्षणाय बलमुपास्व इत्युक्तवन्तः। एषमः FIH पुरुष हॉकी विश्व चषके भारतीय दलेन स्वीयम् अभियानं जयेन समं समारब्धम्। पूल डी इत्येतस्य अन्तर्गतं क्रीड्यमाने स्वीये प्रथमे द्वन्द्वे भारतेन स्पेन् दलं 2-0 इति अङ्कान्तरालेन पराभूतम्। भारतीयदलपक्षतः प्रथमं गोलकम् अमित रोहिदासः साधितवान्। तत्रैव द्वितीयं गोलकं हार्दिकसिंहः विहितवान्। भारतीयं दलं स्वीयाम् अग्रिमां स्पर्धां श्वः इंग्लैंड दलं विरुध्य खेलिष्यति। मकर संक्रांत्यवसरे वाराणस्यां श्रद्धालवः गंगा नद्यां पवित्रस्नानं कृतवन्तः। मकर संक्रांति दिवसे सूर्यः उत्तरायणे भवति। अस्मिन् दिने मकर राश्यां सूर्यः प्रविशति। एतदर्थम् एषः दिवसः मकर संक्रांति इति नाम्ना अभिधीयते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।